ॐ श्रीगुरुभ्य नमः ॐ श्रीगणनाथाय नमः ॐ श्रीसरस्वते नमः इति श्रीपार्वती अष्टोत्तरशतनामवळि ॐ पार्वते नमः ॐ महादेवे नमः ॐ जगन्मात्रे नमः ॐ सरस्वते नमः ॐ चिण्डिकाय नमः ॐ योगजनन्ये नमः ॐ सर्वदेवादिदेवताय नमः ॐ गौर्ये नमः ॐ परमाय नमः ॐ ईसायने नमः ॐ नागेन्द्रतनाय नमः ॐ सत्ये नमः ॐ ब्रह्मचारिणे नमः ॐ सर्वाण्ये नमः ॐ देवमात्रे नमः ॐ त्रिगौचन्ये नमः ॐ ब्राह्मण्ये नमः ॐ वैष्णवे नमः ॐ रौत्रे नमः ॐ कालरथे नमः ॐ तपस्विन्य नमः ॐ शिवदुत्यै नमः ॐ विशालाक्षमः ॐ चामुण्डाय नमः ॐ विष्णुसोदर्यै नमः ॐ चिक्कलाय नमः ॐ चिन्मयाकारय नमः श्रमचिन्यै नमः ॐ आत्यायिन्यै नमः ॐ कालरूपाय नमः ॐ गिरिजाय नमः ॐ नमः ॐ पवान्य नमः ॐ मातृकायै नमः ॐ श्रीमात्रे नमः ॐ महागौर्यै महा नमः ॐ रामाय नमः ॐ शि शुचिताय नमः ॐ ब्रह्मस्वरुपिये नमः ॐ राजलक्ष्मणे नमः ॐ शिवप्रियाय नमः ॐ नारायणायै नमः ॐ महाशक्ते नमः ॐ नवोदाय नमः ॐ भाग्यधैन्य नमः ॐ अन्नपूर्णाय नमः ॐ सदानन्दाय नमः ॐ यौवनाय नमः ॐ मोहिन्यै नमः ॐ अज्ञानशिक्य नमः ॐ ज्ञानगम्याय नमः ॐ नित्याय नमः ॐ नित्यस्वरूपिणै नमः ॐ पुष्पकाराय नमः ॐ पुरुषार्थप्रदायिन्य नमः ॐ महारूपाय नमः ॐ महारौद्रे नमः ॐ कामाक्षे नमः ॐ वामदेवे नमः ॐ वरदायै नमः ॐ वायन्नाशिन्य नमः ॐ व्ये नमः ॐ वचन्ये नमः ॐ वाराह्ये नमः ॐ विश्वतोषिन्य नमः ॐ वर्धन्याय नमः ॐ विशालाक्षाय नमः ॐ कुलसम्प्रदायिन्य नमः ॐ सुखदुःखे च दक्षायै नमः ॐ अम्बायै नमः ॐ निकलयोगिन्यै नमः ॐ कमलायै नमः ॐ कमलाकारये नमः ॐ रक्तवर्णाय नमः ॐ कलानिदयै नमः ॐ मधुप्रियाय नमः ॐ नमः य नम ओम जनस्थानाये नम ओम वीरपत् नम ओम विरूपाक्ष नम ओम वीराजिताय नम ओं हेमवासा नम ओम सृष्टि नम ओम, ओम, ओम रंजनाय नम यवनकाराय नमः ॐ परमेशप्रियायै नमः ॐ परायै नमः ॐ पुष्पि नमः ॐ सदापुरस्थायिन्ये नमः ॐ तरोल्मूलतलङ्गदायै नमः ॐ अरवाहसमायुक्ताय नमः ॐ मोक्षपराय नमः ॐ रभावाय नमः ॐ मुक्तायै नमः ॐ परमन्त्रायै नमः ॐ करप्रदायै नमः ॐ वाग्भवयै नमः ॐ देव्यै नमः ॐ क्लीं कारिण्ये नमः ॐ संविदे नमः ॐ ईश्वर्ये नमः ॐ क्लीङ्कारय नमः ॐ साम्भवे नमः ॐ प्रणवात्मिकायै नमः ॐ श्रीमहागौर्यै नमः ॐ शुभप्रदाय नमः